श्रीगणेशाय नमः। सर्वे ऊचुः ॐ यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः स्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नास्तथानेकरूपः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीश स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु षोष्ठसिद्धिरवाप्नुयात् यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेद् बन्धगतं राजवन्द्यं न संशयः। विद्याकामो लभेद् विद्यां पुत्रार्थी पुत्रमाप्नुयात् वाञ्छिताल्लभते सर्वान् एकविंशतिवारतः यो जपेत् परया भक्त्या गजाननपरो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभु। श्रीगणेशाष्टकं सम्पूर्णम्।